प्रथममुपयन्तस्मिन्नेव तेन लोके प्रतिष्ठन् दिगोष्टोमन् तृतीयमुपयन्तम् दरिक्षगेव तेन प्रतिष्ठम् त्रायष्टोमन् तृतीयमुपयन्तमस्मिन्नेव तेन लोके प्रतिष्ठन् तीयम् वावज्योतिरन्तरिक्षम् गौरसा वा युर्येतान् स्तोमानुपयन्तेष्वेव तम् लोकेण सत्यः प्रतिष्ठम् तोयन्ति ते सग्रस्तुता विराजमभिसंवर्जन्ते ोणस्तु वर्गो वै लोको ज्योतिरोग्विरालोर्जमेवावरुन्धते तेन क्षुधार्तिमार्थम् चक्षोधुकाभवम् यक्षुत्सम्बाधाय बहि सत्रणोऽग्निष्टोमावहितः प्रसीता उच्चामध्येनाद्यन्तस्तदेतत्परिगद्देव चक्रय्यते तेनरहेरजन्ति देव चक्रमेव समारोहन्तरिष्ठीते स्वस्ति नमस्तिमदेशरहेणयम् षड्वादशवर्षेण प्रतिष्ठन्ति भैरो ज्योतिषायन्ति भैरेव वर्गे लोके प्रतिष्ठन्तो यन्ति द्वौषणो भवदस्तानि द्वादशाः संवर्ध्यन्ते द्वादशो वै पुरुषोऽप्येषक्षौ द्वौ बाहू आत्मादिशिरस्य चत्वार्यङ्गानि स्तनौ द्वादशो तत्पुरुषमनुपर्यावर्तन्ते त्रयःषणः भवन्ति तान्यष्टादशाः सम्पद्यन्ते न पाण्यानि न वै पुरुषे प्राणास्तत्प्राणानुपर्यावर्तन्ते चत्वारःषणः भवन्ति तानि चतुर्विंशतिरः सम्पद्यन्ते चतुर्विंशतिरर्धमासास्तत्संवत्सरमनुपर्यावर्तन्ते प्रतिष्ठितः संवत्सर इति खलु बाहुर्वर्णेन प्रतिष्ठायानित्येतावद्वै संवत्सरस्य ब्राह्मणं यावन्मासो मासिमास्तेव प्रतिष्ठन्तो यन्ति मेढस्त्वापजतैरवतुलोहिरग्रेवश्चागैश्वर्मजलवर्ध्यावर्णा ब्रह्मणा प्रक्षोमेधेनन्यग्रोधश्च पथैर्दुर्बलवूर्जा गायत्रीं लोभिस्त्रवत्सोमेनवन्ते स्थावन्ते स्वावन्तु प्रियन्त्वा मरिष्ठमाप्यानान्निधीनान् त्वानिधिपतिगं हवामहे वसोममा ओप्याभ्यस्वाहा कौल्याभ्यस्वाहा विकर्याभ्यस्वाहा वट्याभ्यस्वाहा कन्याभ्यस्वाहा हृद्याभ्यस्वाहा सोद्याभ्यस्वाहा सरस्याभ्यस्वाहा वैशन्तिभ्यस्वाहा पल्वल्याभ्यस्वाहा वर्ष्याभ्यस्वाहा वर्ष्याभ्यस्वाहा साधुनेभ्यस्वाहा पुष्पाभ्यस्वाहा स्यन्तमानाभ्यस्वाहा स्थावराभ्यस्वाहा नादेयेभ्यस्वाहा सैन्धवेभ्यस्वाहा समुद्र्याभ्यस्वाहा सर्वाभ्यस्वाहा अभ्यस्वाहा वहन्तेभ्यस्वाहा परिवहन्तेभ्यस्वाहा सुमन्तं वहन्तेभ्यस्वाहा शीघ्रं वहन्तेभ्यस्वाहा शीभं वहन्तेभ्यस्वाहोग्रं वहन्तेभ्यस्वाहा भीमं वहन्तेभ्यस्वाहाम्भोभ्यस्वाहा नभोभ्यस्वाहा महोभ्यस्वाहा सर्वस्मै स्वाहा यो अर्वन्दन्निजागं सरितमभ्यवेति वरुणः परोमर्तः परश्वा अहं च पञ्चवृत्रहन् सम्भवोपधैभ्यः अरातीवादिवोर्णौ शूरमहं सती भद्रा इन्द्रस्य रातयः अभिकर्त्वेन्द्रभूतसज्वन्नते विव्यङ्महिमानगुणजागुंसे स्वेनाभिवृत्रं सर्वराजघण्टनचत्रनन्तम् विविधद्विषाते नमो राज्ञे नमो वरुणाय नमोऽश्वाय नमः प्रजापतये नमोऽधिपतये अधिपतिरस्कधिपतिं मा कुर्वधिपतिरहं प्रजानां भूयासम्माद्धेयमैधेत्युपागताय स्वाहा लब्धाय स्वाहा हुताय स्वाहा मयोभोर्वातो अभिवातो स्रावोर्जस्पतिरोषधीरादिशन्तान् ीवस्वतेर्जीवधन्याः पिबन्तवसाय पद्धते रुद्रमणा यास्वरूपा विरूपायेकरूपाया सामज्ञनिष्ठ्या नामानि वेद यान्यरसस्तवदेवचक्रस्थाभ्यः पर्जन्यमहि सर्वयच्छा या देवेषु तदमवैर्यन्तया साकं सोमो विश्वारूपाणि वेद तास्मभ्यं वयसा पिण्डमानाः प्रजापतिरिन्द्रगोष्ठेरिः प्रजापतिर्मह्यमेतावदानो विश्वैः देवैः पृथिवीः संविधानः शिवाः सतेर्मनो गोष्ठमागस्तासां वयं प्रजातनं ददेम
स्वाहेहरमदिस्वाहेहरमदिस्वाहामहेमोषुत्रावाणम् यज्ञस्मिदासेत् पूर्वजित्यज्ञस्मिदासेत् बृहद्वयः यज्ञस्मिदासेत् पिशङ्गिना यज्ञस्मिदासेत् पिलिप्पिना यौरासेत् पूर्वजित्यश्वहासेत् बृहद्वयः धात्मिरासेत् पिशङ्गिना विरासेत् पिलिप्पिना कश्चिदेकाकेशमुस्विज्जायते पुनः यज्ञस्मिध्यमस्य भेदनम् यज्ञस्मिदापमनम् महते सोऽग्निरेकाकेशरचन्द्रमाजायते पुनः अग्निर्हिमस्य भेदनम् भोगिरापमनम् महते पृच्छामि त्वा परमन्तम् पृथिव्याः पृच्छामि त्वा भुवनस्य नाभिम् पृच्छामि त्वा विष्णोऽश्वस्तलेनः पृच्छामि वाचः परमम् व्योम वेदिमाहुः परमन्तम् पृथिव्या यज्ञमाहुर्भुवनस्य नाभिम् सोमवाहुर्विष्णो अश्वस्तलेनो ब्रह्मैव वाचः परमम् व्योम अम्बे अम्बान्यम्बिके न पालयति कश्चन सुरस्त्यश्वकः सुभगेकाम्बेलवासिन सुवर्गे लोके सम्प्रोन्वाथाम् आहमजानि गर्भधमात्मजाति गर्भधम् तौ सह चतुरः पदस्थम् प्रसारयामहे वृषावागम् रेतोधारेतो दधातो सख्यो जगन्धे जञ्जिमुदञ्जिमन्वज स्त्रीणान्येव भोजनो याताम् विदधावनः यस्त्रीणामपेक्षः यहाताम् कृष्णेन परावधेत् अम्बे अम्बाल्यम्बिके नमायसति कश्चन सदस्यश्वकः ऊर्ध्वामेनामुच्छयताद्वेणुभारङ्गिराविव अथास्यामध्यमे सदागम् शीते वाते पुनन्निव अम्बे अम्बाल्यम्बिके नमायसति कश्चन सदस्यश्वकः निर्धरणेन पमत्येन पुष्टम् पशुमन्यते शूद्राय दर्जिना दानपोषाय धनायति अम्बे अम्बाल्यम्बिके नमायभति कश्चन सदस्यश्वकः ये यकाशिकुन्धिकाः सर्पति आहतम् गभेपथो निजद्गुणे दिधानिका अम्बे अम्बाल्यम्बिके नमायभति कश्चन सदस्यश्वकः माताचरे पिताचरेऽग्रम् वृक्षस्य लोहतः वसुधामेतिरे पिता गभे मुष्टिमदगम् सयत् अधिकावण्णाकारिणम् विष्णोरश्वस्य वाजिनः स्वरमुखागरत्मनायोगुंसितारिषत् आपोहिष्ठामजोभुवस्तानभूवर्जेर्धातना महेर्णाय चक्षते योगश्यपतमोरदस्तस्य भाजयते हनः कुशतेरिव मातरः तस्मारङ्गमापो यस्य क्षराजन्वथा आपो नरखाजनः भोर्भवस्वरपदवस्ताञ्जन्तगायत्रेण छन्दसा रुद्रास्त्वाञ्जन्तैष्टुभेन छन्दसा रुच्यास्त्वाञ्जन्तजायतेन छन्दसा यद्वातो अपोरवलिन्दस्य सुलभम् प्रियाम् एतज्ञस्तोतरेतेन प्रथा पुनरः स्वभावत्रयाचिनः गायेच्छाचेन यशो यव्यायी गव्यायागेतद्देवान्नवत्तैरन्नमद्धि प्रजापते युञ्जन्ति ब्रद्धमरुषञ्चलन्तम् परितस्थुलः भोजन्तेनो जनाधिवि युञ्जन्तिस्य काम्याहैर्वक्षसारथे सोनाधुस्तोनुबाहुधा एतन्नर्मन्न एतवेते सोमर्यापेशते तमुषद्भिर्जायथाः प्राणाय स्वाहा व्यानाय स्वाहा प्राणाय स्वाहा स्नानभ्यः स्वाहा सन्तानेभ्यः स्वाहा वैसन्तानेभ्यः स्वाहा पर्वभ्यः स्वाहा सन्तानेभ्यः स्वाहा शरीरेभ्यः स्वाहा यज्ञाय स्वाहा दक्षिणाभ्यः स्वाहा स्वर्गाय स्वाहा लोकाय स्वाहा सर्वस्मै स्वाहा जिदाय स्वाहा जिदाय स्वाहा भिहिताय स्वाहा नभिहिताय स्वाहा युक्ताय स्वाहा युक्ताय स्वाहा सुयुक्ताय स्वाहोद्युक्ताय स्वाहा विमुक्ताय स्वाहा प्रमुक्ताय स्वाहा वञ्चते स्वाहा परिवञ्चते स्वाहा भुम्वञ्चते स्वाहा नुवञ्चते स्वाहोद्वञ्चते स्वाहा यते स्वाहा धावते स्वाहा तिष्ठते स्वाहा सर्वस्मै स्वाहा ॐ दामो वा एतत्
तत्सत्रवासदा शृङ्गाः सते शृङ्गारिणो जायन्ता इति कामेन तासान्नसमाधानशृङ्गान् जायन्तता उपतिष्ठन्नरात्स्मेत्यजाधान्नाजायन्तता संवत्सरभाक्तोतिष्ठन्नरात्स्मेतिजाधाञ्जायन्तराधाञ्जनता उभये तिष्ठन्नरात्स्मेति को सत्यं वै संवत्सरो एवं विद्वागुं तत्संवत्सरमुपयन्त्रध्वरन्ते वदस्मात्तो परावार्णिको वासोपत्वादरसताभिजगह्यस्ते तस्मात् सोपत्सरसतो यद्विद्यते क्रियते तदाप्तमवरुद्धमभिजितं क्रियते समुद्रं वारेते प्रप्लवन्ते ये संवत्सरमुपयन्ति यो वै समुद्रस्य पारं न पश्यति न वेतरमुदेति संवत्सरो वै समुद्रस्तस्यैतत्पारय्यतिरात्रौ एवं विद्वागं तत्संवत्सरमुपयन्त्यनार्तागेवोदनं गच्छन्ति यं वै पूर्वोदिरात्रो सामुत्तरो मनः पूर्वो वागुत्तरः कालः पूर्वो पारमुत्तरः प्रलोधनं पूर्वमुदयनमुत्तरो ज्योतिष्ठोमो वैश्वानरोदिरात्रो भवति ज्योतिरेव पुरस्तात् दशरेण वर्गस्य लोकस्थानुक्षात्यैकविंशः प्रायणीयो भवति चतुर्विंशतिरर्धमासाः संवत्सरः प्रयन्त एव संवत्सरे प्रतिष्ठन्ति तस्य त्रीणि दिशतानि षट्टिश्चत्वोत्तेयास्तावते संवत्सरस्य रात्रगबुधे एव संवत्सरस्य रूपे आभवन्ति ते सर्गस्थित्यायत्यामुत्तरेणभिष्टरं दिशः भवन्ति षट्वारितमः संवत्सरदुष्टेव संवत्सरे प्रतिष्ठन्ति गौश्चायुष्यमध्यरस्तोमो भवतः संवत्सरस्यैव तन्विषणं मध्यतो दशे प्रजननाय ज्योतिरभितो भवति विमोचनमेव तच्छन्दागस्यैव तद्विमोगीयं त्रितो उभयतो ज्योतिषैव तदहेण सुवर्गं लोकयन्ति ब्रह्मवादिनो वदन्त्यासुरेकेण गन्तीति देवगानेन पथेति ब्रूया छन्दागं सवे देवगानः पन्था गायत्रे दृष्टव्यगते ज्योतिर्मे गायत्रेणौ स्पृष्टगायज्जगते यदेते स्तोमा भवन्ति देवगानेनैव तत्प्रसायन्ति समानगुं देवलोको वेदामदेवलोका देवनयन्त्यन्या अन्यारुतो भवन्ति मनुष्यलोको वारुतो मनुष्यलोका देवान्यमन्यं देवलोकमभ्यारोहन्तायन्तिभिवर्तो ब्रह्मधामं भवति सुवर्गस्य लोकस्याभिवृत्त्याभिर्भवति सुवर्गस्य लोकस्याभिजित्ते भवति विश्वस्य भासिवादिपृष्ठान्युपयन्ति भासिमास्य निग्राह्या गृह्यन्ते भासिमास्येव वीर्यन्दधिमासां प्रतिष्ठित्यान् मासां पृष्ठान्युपयन्ति तस्मादुपरिष्ठा षोडशफलं गृह्णन्ति गावो वागे तत्सत्रवाददा शङ्काः सते शृङ्गानि निदासन्ते तासां दशमासानि षण्णा आसन्नशृङ्गान् निजायन्तताः प्रबन्धनास्मोत्तिष्ठामापदङ्गामपरिस्वरिगेन कामेन न्यषदा वेदितासामुत्वाः प्रबन्धद्धावानामते वासा महादेवेवोद्वादशो मासो संवत्सरं सम्पाद्योत्तिष्ठा वेदितासान् द्वादशे वादिलिङ्गानि प्रावर्तन्तः श्रद्धया वा श्रद्धया वातागिमायास्तु परा उभयो वावता अर्धपदयाश्चतुर्गान्यरन्पदयास्तोत्यभवारन्धवर्धोतिषनुपातो तिष्ठन्नद्वादस्वादशेवं वेदपदेन खलु वागेते यन्ति विन्दति खलु वे चन्द्रत्वादेतदर्थमगणं तस्मादेतद्दोषणे प्रथमेवाधिपृष्ठान्युपयन्ति मध्यममुपयन्ति स्तममुपयन्ति राहुल्यां वैत्रलेकस्यान्धमुपसेदन्ति रक्तं वेधापराभ्यां दोहाभ्यां दुहेरपुतस्ताधोक्षरेयां द्वादशकत्वमुपसेदन्ति संवत्सरकं सम्पाद्योत्तमे भासकत्पृष्ठान्युपेयस्तद्विलबालायज्ञं पशूनवरुन्धरे समुद्रं वागेतेन भारमपारं प्रप्लवन्ते ये संवत्सरमुपयन्ति बृहत्सन्तरे अन्वर्जे यथा मध्ये समुद्रस्य प्रभवन्मध्ये युष्टादत्तदुत्सर्गं बृहत्सन्तराभ्यामित्तां दृष्ट्यां गच्छन्ति सर्वेभ्यो वै कामेभ्यः सन्धिर्दुहे तद्यजमानाः सर्वान् कामानवरुन्धते
समान्यर्जो भवन्ति मनुष्यलोको वाचो मनुष्यलोका देवनगन्त्यन्यदन्यत्सामभवदेवलोको वै सामदेवलोका देवान्यमन्यं मनुष्यलोकं प्रत्यवरोहन्तोगन्ति जगतीमग्रमुपयन्ति जगतीं वै छन्दानं बृहत्पृष्ठानि त्रयत्रिपुंशज्ञस्तो भास्तस्माज्जायागुं सङ्कनीयान् प्रत्यवलोहति वैश्वकर्मणो विद्यते विश्वा देवतेन कर्माणि यजमाना अवरुन्धत आदित्यो गृह्यलय्यं वास्यामेव प्रजलिप्तन्त्यन्योन्यो गृह्येते विजलत्वाय प्रजात्या अवान्तरं वैदशरात्रेण प्रजापतिप्रजा असृतयद्दशरात्रो भवति प्रजारेव तद्यजमानाः सृजन्त एतागुं भवामुदङ्गश्रौड्वायनः सत्तस्यद्धिमुपार्यद्दशरात्रो यद्दशरात्रो भवति सत्यस्यद्ध्याथो जदेव सहस्रविलोपक्रियते तस्यैवैषा शान्तिः यजुभोमोसकुंसदोऽस्यातां महदयात्ये प्रातरणवाकमुपाकुर्यात् पूर्वो वाचं पूर्वो देवताः पूर्वश्चन्दागुं चलन्ते बृहन्मते प्रतिपदं कुर्यात् प्रातःसवना देवेषामिन्द्रं वन्ते सोऽखल्वाहुस्तवनमुखे सवनमुखे कार्येति सवनमुखात् सवनमुखा देवेषामिन्द्रं वन्ते संवेशायोपवेशाय काकत्र्यात् त्रिष्टुभोजगत्यानुष्टुभः पङ्क्त्या स्वाहा छन्दागं शिवे संवेश उपवेशश्चन्दोभिरेवेशान् छन्दागं शिवन्ते तजनीजकं सस्यं विहव्यकं सस्य भगस्तस्य गया सुबीजकं सस्य मेकावद्वाहस्थिरावदेतद्यावदेवात्मदेशां वृन्ते यदि प्रातस्तवने कलशो दीर्घे च वैष्णवेष्टपते सुत्ववीरणयद्वैरज्ञस्यातिरिच्यते विष्णं तच्छिवविष्टमभ्यतिरिक्तते तद्विष्णुशिवविष्णोतिरिक्तदेवातिरिक्तं दधात्यथो अतिरिक्तेनैवातिरिक्तमाप्त्वावरुन्धते यदि मध्यन्दिने दीर्घे च वषत्कारणिधर्मं सामकुर्यवषत्कारो वै यज्ञस्य प्रतिष्ठामेवेनद्गमयन्ति यदि तृतीयतमन एतदेव षडहैर्मासान् सम्पाद्याः मासान् सम्पश्यन्त्यर्धमासैर्मासान् सम्पाद्याः ऋत्तजन्त्यर्धमासैर्मासान् सम्पश्यन्त्यमाभास्यमासान् सम्पाद्याः ऋत्तजन्त्यमाभास्यमासाः सम्पश्यन्ति पौर्णमास्यामासान् सम्पाद्याः ऋत्तजन्ति पौर्णमास्याहिमासान् सम्पश्यन्ति यो वै पूर्णादिन्द्रिपराधन्द्रियः पूर्णादिपौर्णमास्यामासान् सम्पाद्याः ऋत्तजन्ति संवत्सरा एव तत्प्राणं दधतिनः प्राणं दिगदहन्नो तदे यथा विपनद्धो विपदत्येव गुं संवत्सरो विपदेतात्तिमाच्छेयर्यत्पौर्णमास्यामासान् सम्पाद्याः ऋत्तजन्ति संवत्सरा एव तदानन्दधतिनः उदरन्ति नात्तिमाच्छन्ति पौर्णमादेवे देवानागुं सुतो यत्पौर्णमास्यामासान् सम्पाद्याः ऋत्तजन्ति देवानामेव तद्यज्ञेन यज्ञं मृत्युवरोहन्ति विवादे तद्यज्ञं छिन्दन्ति यक्षटकं ततगुं सन्तमथाः ऋत्तजन्ति प्राजापत्यं पशुमानभन्ते प्रजापतिः सर्वा देवता देवताभिरेव यज्ञं सन्तन्वन्ति यन्ति वा एते रुकुना देहं सृजन्ति वीरं खलु वा एतत्सवनं यत्सान्नाय्यं भवति तेनैव सवनान्नयन्ति समबहोज भक्षयन्ते तत्स्वमेधाख्ये तर्हि यथायतनं वा एते सवनं सवनभाजो देवता गच्छन्ति देहवृत्तिगन्ति नु सवनं परोडाधान्यर्गवन्ति यथायतना देवसवनभाजो देवता अवरुन्धतेष्टागपालान् प्रातस्य वनजेकादशगपालान् बाध्यञ्जिने सुवने द्वादशगपालागस्ततीयसवने छन्दागस्तेव त्वावरुन्धदेवैश्वरेवं चलन्ततीयसवने तत्रवन्ति वैश्वदेवं वेततीयसवनं तेनैव ततीयसवनान्नयन्ति उत्सृज्या मात्सृज्या
ब्रह्मवादिनस्तद्बाहुरुत्सृज्य देवेत्यमावास्यायाञ्चमोर्णमास्याञ्चोत्सृज्यमित्याहुरेते यज्ञम् वहनगिरिजेत्वामनोत्सृज्येत्याहुर्ये अवान्तरम् यज्ञम् भेदाते इति या प्रथमाद्यष्टकादस्यामुत्सृज्यमित्याहुरेष वै मासो विसरयति नादिष्टमुत्सृजे यज्ञनादिष्टमुत्सृजे यत्यादशे पुनः परिजात्वावे मध्येषु रहस्य सम्पद्ये दृढहैर्मासाम् सम्पाद्य यत्सप्तमहस्तस्मिन्नुत्सृजे यस्तदग्नये वसुमते पुरोडाशमट्टाकपालन्यर्पवेयुरेन्द्रन्दधीन्द्राय मरुत्पदे पुरोडाशमेकादशकपालम् वैश्वदेवम् द्वादशकपालमग्नेर्वै वसुमतः प्राणस्तवनय्यनग्नये वसुमते पुरोडाशमष्टाकपालन्यर्पवन्ति देवतामेव तद्भागिनीम् कुर्वन्ति सवनमष्टाभिरुपयन्ति गदैन्द्रन्दधिभवतीन्द्रमेव तद्भागधेयान्नश्चावयन्तीन्द्रस्य वे मरुत्पदो माद्यन्ति नगुम् सवनय्येन्द्राय मरुत्पदे पुरोडाशमेकादशकपालन्यर्पवन्ति देवतामेव तद्भागिनीम् कुर्वन्ति सवनमेकादशभिरुपयन्ति विश्वेषाम् वै देवानाम् प्रभुमताम् तृतीयसमयद्वैश्वदेवम् द्वादशकपालन्यर्पवन्ति देवतामेव तद्भागिनीम् कुर्वन्ति सवनम् द्वादशभिरुपयन्ति प्राजापत्यम् वसुमानभन्ते यज्ञावे प्रजापतिर्यज्ञस्यारुणस्वर्गायाभिभक्त इदर्शन्मासो ब्रह्मधामम् भवति ब्रह्मवाभिभक्तो ब्रह्मणैव तत्सुवर्गम् लोकमभिवर्तकम् तोयन्ति प्रतिकूलविवहीतः सुवर्गो लोकयन्द्रकृन्नाभरविनापुत्रे यथा शिक्षानो अस्मिन् कुरुहो दयामुनिजीवा ज्योतिषेमहे चमुदायितागुषन्मासो ब्रह्मधामम् भवत्यम् वे लोको ज्योतिः प्रजा ज्योतिरिममेव तल्लोकम् पश्यन्तोऽभिवदन्तायन्ति देवानाम् वा अन्तम् जग्मुषामिन्द्रियम् वीर्यमपाक्रामत्तत्क्रोशेनावारुन्धर तत्क्रोशस्य क्रोशत्वम् यत्क्रोशेण तारस्यान्ते स्तुवन्ति यज्ञस्यैवान्तम् गत्वेन्द्रियम् वीर्यमवरुन्धरे तत्रस्यामनीयस्यान्ते स्तुवन्त्यज्ञमेवोपद्रष्टारम् कृत्वद्धिमुपयन्ति प्रजापतेर्हृदयेन वृद्धानेन्द्रस्तुवन्ति प्रेमाणमेवास्य गच्छन्ति श्लोके पुरस्तात् सततस्तुवन्ति श्लोकेन पश्चाद्यज्ञस्यैवान्तम् गत्वा श्लोकभाजो भवन्ति नवभिरद्भर्गिरुद्गाय नवे पुरुषे प्राणाः प्राणानेव यजमानेषु दधाति सर्वा ऐन्द्रियो भवन्ति प्राणे देवेन्द्रियेन्द्रसत्यप्रतिहिताभिरुद्गायस्तात् पुरुषः सर्वाण्यन्यानि शेष्णाङ्गानि प्रत्ययभिरेव न पञ्चदशगुणसन्तरम् भवतीन्द्रियमेवावरुन्धरे ैवतेन जायन्तरेकविपुंशम् भद्रम् द्विपदा सुप्रतिष्ठिते पत्रमुपगायन्त्यविशनत्वाय प्रजात्यै प्रजापति प्रजा असजरसो कामयतासा महगौराज्यम् वरेयामि आसागौराजनेनैव राज्यम् वर्ये तद्राजनस्य राजरत्नै यत्राजनम् भवति प्रजानामेव तद्विजमाना राज्यम् वरयन्ति पञ्चविपुंशम् भवति प्रजापतेरात्यै पञ्चभित्तिष्ठन्तस्तुवन्ति देवलोकमेवाभिजयन्ति पञ्चभिराधीनामस्य लोकमेवाभिजयन्ति सम्पद्यन्ते तदा कलाभिरानन्दम् विरादेवान्नाद्यमवरुन्धते पञ्चधामि निषद्यस्तुवन्ति पञ्चविशो विश्वेव प्रतिष्ठन्ते कैकजास्तुतयामानन्ति दिग्भयेवान्नाद्यकम् सम्भरन्ति लाभिरज्जातोऽज्ञायति दिग्भयेवान्नाद्यकम् सम्भृत्यते च आत्मन्दधते तस्मादेकः प्राणः सर्वाण्यङ्गान्यवत्यसो यथा सुपर्णवत्प्रदिश्यच्छिरमुत्तमम् पुरतैवमेव तद्यजमानाः प्रजानामुत्तमा भवन्त्यासन्ति उद्गातारोहति साम्राज्यमेव गच्छन्ति प्रेञ्चकम् भोगानागस्यैव पृष्ठकम् रोहन्ति भोर्चावद्वर्गभ्रद्रस्यैव विष्टवम् गच्छन्ते तावन्तो वेदेव लोकास्तेष्वेव यथा पूर्वम् प्रतिष्ठन्ति सो आक्रमणमेव तत्से अङ्गिलमानाः कुरुतये सुवर्गस्य लोकस्य समष्ट्यै
अर्चेन मे सहस्रशः प्रजापतिः प्रजा असृजताभ्यैलान्धेनान्दोतामवानन्धयर्त्यम् भवति प्रजादेव निर्दियमानास्त्रियन्तैलान्नम् भवति प्रजाभ्यदेव दृष्टाभ्यैलान्दोतामवरुन्धते तस्माद्यागम् समागम् सत्रगम् समर्थम् शोधकास्तागम् समाम् प्रजायज्ञादामोर्जमादतेयागम् समाव्यद्धमक्षोधकास्तागम् समाम् प्रजानज्ञादा विषमोर्जमानदमुत्क्रोधम् कुर्वते कथा बन्धान्मुचानामुत्क्रोधम् कुर्वत एवमेव तद्यजमानादेव बन्धान्मुचानामुत्क्रोधम् कुर्वत विषमोर्जमात्मन्धानापालश्चलन्भवतियाय पूर्णश्चेन्द्रियायुष्येवेन्द्रिये प्रतिष्ठन्त्याजिन्धावद्यनभिजितस्याभिजित्येन्द्रियेण समाघ्नन्ति परमावानेतावा यादुम् तभो परमामेव वाचमवरुन्धरे भूमिदम् ऋतुमाघ्नन्ति गीवेमात्मविष्टादामेवावरुन्धते सर्वा वाचो वदन्ति सर्वासाम् वाचामवरुद्ध्याक्षेतेन्द्रियस्यावरुद्ध्यान्यक्रोशति प्राण्यस्य गुंसतिः क्रोशति पुनः देवेनान् सगः प्रसगुंसति भूतेष्टेमान्नाद्यम् दधात्रिषिकृतम् च वागेष्टे देवकृतम् च भूर्भैर्मासेन वरुन्धरेर्भूतेच्छदागुंसावानि भवन्ति भयस्यावरुद्धीयन्ति वागेष्टे मिथुनादेव संवत्सरमयन्त्यन्तर्वेदि मिथुनौ सम्भवतस्तेनैव मिथुनान्नयन्ति शर्मावभिन्दन्ति पाप्मानमेवेषामभिन्दन्ति पापनात्सेर्मातिम्यात्सेरित्याह सम्प्रत्ययभेदाम् पाप्मानमभिन्दन्ति कुम्भानसिद्धायदाश्चोमाज्जालीयम् परिवृत्यन्ति पदो निघ्नतीर्णम् वसुङ्गायन्त्योपसवै देवानाम् परमन्नाद्यम् परममेवान्नाद्यमवरुन्धरे पदो निघ्नन्ति महीयामेवेषु दधति पृथिव्यै स्वाहान्तरिक्षाय स्वाहा दिवे स्वाहा सम्प्लोक्ष्यते स्वाहा सम्प्रोपानाय स्वाहा सम्प्लुताय स्वाहा मेघायिष्यते स्वाहा मेघायते स्वाहा मेघिताय स्वाहा मेघाय स्वाहा निहाराय स्वाहा निहाकारे स्वाहा प्रासदाय स्वाहा प्रसदाकारे स्वाहा विद्योतिष्ठते स्वाहा विद्योतमानाय स्वाहा संविद्योतमानाय स्वाहा स्तनयिष्यते स्वाहा स्तनयते स्वाहोग्रग्स्तनयते स्वाहा वरिष्यते स्वाहा वर्षते स्वाहाभिवर्षते स्वाहा परिवर्षते स्वाहा संवर्षते स्वाहा नुवर्षते स्वाहा शीगायिष्यते स्वाहा शीगायते स्वाहा शीगिताय स्वाहा प्रोहिष्यते स्वाहा पृष्णुते स्वाहा परिपृष्णते स्वाहोग्रहीष्यते स्वाहोगृह्णते स्वाहोगृहीणाय स्वाहा विप्लोष्यते स्वाहा विप्लवमानाय स्वाहा विप्लुताय स्वाहा तत्सते स्वाहा तपते स्वाहोग्रमातपते स्वाहर्भ्य स्वाहा इदभ्य स्वाहा कामभ्य स्वाहाङ्गिरोभ्य स्वाहा वेदेभ्य स्वाहा गाथाभ्य स्वाहा नागाजगुंसेभ्य स्वाहा रैभीभ्य स्वाहा सर्वस्मै स्वाहा दत्मते स्वाहा दन्तकाय स्वाहा प्राणिने स्वाहा प्राणाय स्वाहा मुखपदे स्वाहा मुखाय स्वाहा नासिकपदे स्वाहा नासिकाय स्वाहा क्षण्पदे स्वाहा दक्षिकाय स्वाहा कर्णिने स्वाहा कर्णकाय स्वाहा शीर्षण्पदे स्वाहा शीर्षकाय स्वाहा पद्मते स्वाहा पादकाय स्वाहा प्राणदे स्वाहा प्राणदे स्वाहा वदने स्वाहा वदते स्वाहा पश्यते स्वाहा पश्यते स्वाहा शृण्वते स्वाहा शृण्वते स्वाहा मनस्मिने स्वाहा मनसे स्वाहा नेतस्मिने स्वाहा नेतस्काय स्वाहा प्रजाभ्यः स्वाहा प्रजननाय स्वाहा लोमवते स्वाहा लोमकाय स्वाहा त्वजे स्वाहा त्वक्काय स्वाहा चर्मन्वते स्वाहा चर्मकाय स्वाहा लोहितवते स्वाहा लोहिताय स्वाहा मागुंसन्वते स्वाहा मागुंसकाय स्वाहा स्रावभ्य स्वाहा स्रावकाय स्वाहा स्तन्वते स्वाहा नस्तिकाय स्वाहा मज्जन्वते स्वाहा मज्जकाय स्वाहाङ्गिने स्वाहा नङ्गाय स्वाहात्मने स्वाहा नात्मने
स्वाहा सर्वस्मै स्वाहा कस्त्वायनक्तसत्त्वायनक्त विष्णुस्त्वायनक्तस्य यज्ञस्यर्धेमख्यकं सन्नत्याहुष्मैता वायायत्वा प्राणायत्वा पानायत्वा व्यानायत्वा व्युष्टेत्वा रय्येत्वा राधयेत्वा घोषायत्वा पोषायत्वा घोषायत्वा प्रच्युत्येत्वा अग्नये गायत्राय त्रिपते रासन्तलाय वासन्तायाष्टाकपाल इन्द्राय प्रेष्टुभाय पञ्चदशाय मार्गदाय ग्रेष्मागैकादशकपालो विश्वेभ्यो देवेभ्यो नागदेभ्यः सप्तदशेभ्यो वैरूपेभ्यो वार्षिकेभ्यो द्वादशकपालो मित्रावरुणाभ्यामानुष्टुभाभ्यामेकविगुंसाभ्याम् वैराजाभ्यागुंसारदाभ्याम् पयस्याबृहस्पतये पान्ताय त्रिनवायुषाक्वराय हैमन्तिकाय सरस्वपित्राय छन्दसाय त्रयस्त्रिगुंसाय देवताय देशराय द्वादशकपालो दित्ये विष्णुपत्ने चतुरग्नये वैश्वानराय द्वादशकपालो नमस्ते शरुक्काय एककपालः यो वा अग्नावग्निः क्रियते यश्च सोमो नागातको देश आदित्यैरग्ने सोमीयो देशरद्रो यश्चीयते यत्सञ्चितेऽग्नाभेतानि हवेकं श्रियगर्भवेदेश एव रुद्रोषान्तमुपोत्थाय प्रजान् पशूनिगतमानस्याभिमन्येन यत्सञ्चितेऽग्नाभेतानि हवेकं श्रियगर्भपतिभागधेजेनैवैमकौशमगतिनास्य रुद्रोषान्तमुपोत्थाय प्रजान् पशूनभिमन्यते दशहवेकंषि भवन्ति न वै पुरुष प्राणानाहृतसमे प्राणानेव यजमाने दधात्य षोडशाक्षरा विराडन्नं विराट् विराज्येवान्नाद्ये प्रजतिष्ठत्कृतिभिर्वादेश छन्दोभिस्तोमे पृष्ठैश्चे द्रव्ययित्याहुर्यदेतानि हवेकंषि निर्गमत्कृतिभिरेवेण छन्दोभिस्तोमे पृष्ठैश्चिनुतेजसस्तिपानेनाभिजित्याहुर्यदेतानि हवेकंषि निर्गमतिदिशामभिजित्या इन्द्रं देवा अयाजगन् तस्मादिन्द्रसमगेतयामनुं मनुष्याः तस्मान्मनुषवोरिषेन्द्रो देवानां मनुष्याणामेवं भवति एवं विद्वा वेदयेत्यायजते दिग्पदे पुरोर्वाक्या भवन्ति सर्वासां दिशामभिजित्यै यः प्राणतो निमिषतो महित्वे गयित्राजा जगतो बभूव यदीशे अस्य द्विपदस्तस्मरः कस्मै देवाय हविषा विधेम उपयामगृहीतोऽपि प्रजापतये त्वानुष्टं गृह्णामि तस्य देव्यौर्महिमा नक्षत्राणि रूपमादित्यस्य तेजस्तस्मै त्वामहिम्ने प्रजापतये स्वाहा यस्त्मदाप्रजायस्य विश्व उपासते प्रतिशय्यस्य देवाः यस्य छायामदय्यस्य मध्यः कस्मै देवाय हविषा विधेम उपयामगृहीतोऽधिप्रजापतये त्वाजुष्टं गृह्णामि तस्य ते पृथिवीमहिमौषधयो वनस्पतयो ऋतुमग्निस्तेजस्तस्मै त्वामहिम्ने प्रजापतये स्वाहा ब्रह्मन् ब्राह्मणो ब्रह्मवर्चसीजायतामास्मिन् राष्ट्रे राजन्दैरविश्वोलो महारथो जायताम् दोग्धीधेनुर्मोढानद्वानाहुस्पत्तिपुरन्धर्योषायुष्टोरथेष्ठाः सभे योगिजमास्य गिजमानस्य वीरो जायतान्निकामे निकामेनः पर्जन्यो वर्षुत फलिन्यो नवोटधयः पच्यन्ताम् योगक्षेमो नः कल्पताम् आक्राने वाजे पृथिवीमग्निरमगतराज्यर्वाक्राने वाज्यन्तरिक्षं वागिञ्जिरमगतराज्यर्वाज्यां वाज्याक्रग्यस्तोर्यञ्जिरमगतराज्यर्वाग्यस्ते वाजनयङ्गनत्तारभे स्वस्तिमासं पारय वायुस्ते वाजनयङ्गनत्तारभे स्वस्तिमासं पारयादित्यस्ते वाजनयङ्गनत्तारभे स्वस्तिमानं पारय प्राणधीषु प्राणं मे दृगुह ज्ञानधिगसि ज्ञानं मे दृगुहापानधिगस्य बाणं मे दृगुहचक्षुरचक्षुर्मयिधेहि श्रोत्रमधिश्रोत्रं मयिधेह्यायुरस्यायुर्मयिधेहि
यज्ञबीजम् पष्टावर्जन्यः पक्तासस्यगुं सुविप्पला ओषधयस्वधिकरणेजगुं सोपसुरनोऽग्निस्वध्यक्षमन्तरिक्षगुं भवमानः सोपस्थानाद्यौ शिवपसोतपलेशाभोर्नमहोरात्रे पञ्चदशिनार्धमासास्त्रिगुंशमासात्युक्तार्धवशान्तः संवत्सरः आज्ञेयोष्टागपालः सौम्यश्चरुस्वामित्रोष्टागपालः पौष्टश्चरो रौद्रश्चरुरङ्गेवैश्वानरागद्वादशकपालो मृगाघरे गतिनागच्छेदग्नये होमुजयट्टागपालः सौर्यम् पयोमागव्य आज्यभागः अग्नयेकम् होमुजयष्टागपाल इन्द्राजागम् होमुजयेकादशकपालो वित्रावरुणाभ्यामा गोमुग्भ्याम् पयस्यावायोसा वित्रा गोमुग्भ्याम् चतुरस्रभ्यामा गोमुग्भ्याम् धानावर्धये नोमुग्भ्यस्तप्तकपालो विश्वेभ्यो देवेभ्यगे नोमुग्भ्यो द्वादशकपालो नमस्ते चतुरट्टगेवैश्वानरागद्वादशकपालो अभ्यामा पृथिवीभ्यामगुम् होमुग्भ्यान्दिकमानः अग्नये समनमत्पृथिव्ये समनमद्यसाग्यः पृथिव्या समनमदेवम् मह्यम् भद्रास्तन्नतयस्तन्नमन्तु वायवे समनमदन्तरिक्षाय समनमद्यसा वायुरन्तरिक्षेण सूर्याय समनमद्दिवे समनमद्यसा सूर्यो दिवाचन्द्रमदे समनमन्नक्षत्रेभ्यः समनमद्यसा चन्द्रमा नक्षत्रेर्वरुणाय समनमदभ्यस्तमनमद्यसा वरुणोऽद्भिस्साम्ने समनमद्भिजे समनमद्यथा सामत्या ब्रह्मणे समनमक्षत्राय समनमद्यथा ब्रह्मक्षत्रेण राज्ञे समनमद्विषे समनमद्यथा राजा विशारसाय समनमदश्वेभ्यः समनमद्यथा रथोऽश्वैः प्रजापतये समनमद्भूतेभ्यः समनमद्यथा प्रजापतिर्भूतैः समनमदेवम् मह्यम् भद्राः सन्नतयः सन्नमन्तो ये ते पन्थानस्सविदः पूर्व्यासो तेन वो वितता अन्तरिक्षे येभिर्नो अद्य पथिभिस्तुजेभिरक्षा च नो अभिजलेव ब्रूहि नमोऽग्नये पथिभिक्षिते लोकस्पृते लोकमस्मै यजमानाय देहि नमो वायवेऽन्तरिक्षकृते लोकस्पृते लोकमस्मै यजमानाय देहि नमः सूर्याय दिवीक्षिते लोकस्पृते लोकमस्मै यजमानाय देहि यो वा अश्वस्य मेभ्यश्च शिरो वेदशीर्षण्वान्मेभ्यो भवत्युषामा अश्वस्य मेभ्यश्च शिरः सूर्यश्चक्षुर्वादः प्राणश्चन्द्रमाश्रोत्रम् दिशः पादा अवान्तरदिशाः परिशवो होरात्रे निमेषोऽर्धमासाः पर्वाणि मासाः सन्धानाः नृतमोऽङ्गानि संवत्सरात्मानस्मयक्लेशा नक्षत्राणि रूपन्नारका अस्तानि नभो वायुंसान्योषधयो लोपानि वनस्पतयो बाला अग्निर्मुखम् वैश्वानरो व्यात्तकम् समुद्र उदरमन्तरिक्षम् वायुर्द्या वा पृथिवी आण्डौ व्यावाशे पस्वो मोरेतो यज्ञञ्जभ्यते तद्विद्योतते यद्विधो नुते तत्सरणयिर्मे हरितद्वर्षति वागेवास्य वागहर्वाश्वस्य जायमानस्य महिमा पुरस्ताज्जायते रात्रिजेनम् महिमा पश्चादनुजायते रेतौ वै महिमा नावश्वमभिनस्तम् बभूवसुर्हयो देवानवहर्वासुरानश्को मनुष्यान् समुद्रो वा अश्वस्य योनिः समुद्रो बन्धुः सप्तमकाण्डः समाप्तः। कृष्णयजुर्वेदे संहिता सम्पूर्णम्।